शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करशूलपाणिश्च खट्वांगी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वश्रीलोकेश क्षितिकण्ठ शिवप्रियाः उग्रः कपालिकामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोर श्रीपुरान्तकः वृषांको वृषभारूढो भस्मो धूलित विग्रहः सामप्रियस्वरमयश्रयी मूर्तिरणीश्वरः सर्वज्ञः परमात्माक्ष सोमसूर्याग्निलोचनः हविर्यज्ञमयस्सोम पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरिशो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्वारु विक्रमः रुद्रोर्भूतपतिस्थानुरहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः नृणः पशुर्पतिर्देवो महादेवो व्ययो हरिः कुशदन्तभिदव्यग्रो दक्षाध्वरहरो हरः मघनेत्रभिदव्यक्तको सहस्राक्ष सहस्रपात् अपवर्गप्रदोनन्तः सारकः परमेश्वरः एवं श्रीशम्भुदेवस्य नाम्ना स्तोत्तरं शतम्। अथ शिवषडक्षरस्तोत्रम् ओङ्कारबिन्दुसंयुक्तम् नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्कारकाराय नमो नमः। नमन्ति ऋषयो देवा नमन्त्यप्सरांसां गणः नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायण महापापहरं देवं मकराय नमो नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकीह कण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः। यत्र यत्र स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं यः पठेत् शिवसन्निधो शिवलोकमवाप्नोति शिवेन सह मोदते। इति श्रीरुद्रयामले उमामहेश्वर संवादे शिवषडक्षरस्तोत्रं सम्पूर्णम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करशूलपाणिश्च खट्वांगी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वश्रीलोकेश क्षितिकण्ठ शिवप्रियाः उग्रः कपालिकामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः
परशुहस्तस्य मृगपाणिर्जटाधरः कैलासवासी कवची कठोर श्रीपुरान्तकः ऋषांको ऋषभारूढो भस्मो धूलित विग्रहः सामप्रियस्वरमयश्रयी मूर्तिरणीश्वरः सर्वज्ञ परमात्माच्च सोम सूर्याग्निलोचनः हविर्यज्ञमयस्सोम पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्ष गिरिशो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्वारु विक्रमः रुद्रोर्भूतपतिस्थानुरहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः मृढः पशुर्पतिर्देवो महादेवो व्ययो हरिः कुशदन्तभिदव्यग्रो दक्षाध्वरहरो हरः मघनेत्रभिदव्यक्तको सहस्राक्ष सहस्रपात् अपवर्गप्रदोन्नतः सारकः परमेश्वरः एवं श्रीशम्भुदेवस्य नाम्ना स्तोत्तरं शतम्। अथ शिवषडक्षरस्तोत्रम् ओङ्कारबिन्दुसंयुक्तम् नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्कारकाराय नमो नमः। नमन्ति ऋषयो देवा नमन्त्यप्सरांसां गणः नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायण महापापहरं देवं मकराय नमो नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकीह कण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः। यत्र यत्र स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं यः पठेत् शिवसन्निधो शिवलोकमवाप्नोति शिवेन सह मोदते। इति श्रीरुद्रयामले उमामहेश्वर संवादे शिवषडक्षरस्तोत्रं सम्पूर्णम्।